पश्यामि देवांस्तव देव देहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रंहाणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वरा विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तम् अस्यामित्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् अनादिमध्यान्तमनन्तवीर्यम् तेजो राशिं सर्वतो दीप्तिमन्तं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् अस्यामित्वाम् त्वां स्वतेजसा विश्वमिदं तपन्तम् स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन नमेरन्महात्मन् गदीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवासा त्वमक्षरं सदसत् तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परञ्च त्वया तम् विश्वमनन्तरूपा त्वयातम् विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणस्य शङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु स्तु सहस्रकृत्व पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादधपृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोसि सर्वः सर्वं समाप्नोषि ततोसि सर्वः पितासि लोकस्य चराचरस्या त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यो लोकत्रयेप्यप्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायम् प्रसादये महमीशमीढ्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि प्रिया देवसोढुम् अदृष्टपूर्वम् हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितम् मनोमि तदेव मे दर्शय प्रसीद देवेशा जगन्निवासा किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाः भवविश्वमूर्ते सहस्रबाः भवविश्वमूर्ते